पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ॐ विष्णुपादाय श्रीकृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। भगवद गीता महात्म्य by Adi Shankaracharya। हरे कृष्णा। गीता शास्त्रम् इदं पुण्यं यः पठे प्रयतः पुमान् विष्णो पादम् अवाप्नोति भयशोकादिवर्जितः। One who, with a regulated mind, recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. Gita dhyayanashilasya pranayama parasya cha नैव सन्ति हि पापानि पूर्वजन्म कृतानि च। If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. मलिने मोचनं पुंसां जलस्नानं दिने दिने Sakrit-gītāmrita-snānam samsāra-malanaṣanam. One may cleanse himself daily by taking a bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Hanye Shastra Vistaraihi Yasvayam Padmanabhasya Mukha Padmat Vinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literature. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnu vaktrad vinashritam Gita gangodakam pitva punarjanmana vidyate. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in this material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishado gavu dhogda gopalanandanaha Partho vatsa sudhir bhokta dugdam gitamritam mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. Arjuna is the calf. The beautiful nectar of the Gita is the milk, and the fortunate devotees of the fine theistic intellect are the drinkers and enjoyers of that milk. Ekam shastram devaki putra geetam eko devo devaki putra eva eko mantrastasya namani yani karmapyekam tasya devasya seva. There need be only one holy scripture, the divine Gita,
sung by Lord Shri Krishna, the only worshipable Lord, Lord Shri Krishna, the only mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, devotional service unto that supreme worshipable Lord, Shri Krishna. Hare Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna. Hare Krishna, Mataji, thank you. Hare Krishna, Mataji, thank you so much. So now we have again reached for next, the most auspicious and magnanimous Ekadashi, that is Vardhini Ekadashi, which occurs during the dark fortnight of the month of Vaishakha. It is stated in the Shastras, and we believe whoever observes the complete fast on this sacred day has got the ability, has got the boon to get rid of all sins, just like how King Mandata was also liberated. There are several other kings and many other devotees who have got the benefit. Welcoming you all for the special Ekadasi recitation. In the upcoming days, we have a very grand celebration in our temple. As you already know, this month, April 2023, 22nd, we have Grand Ratha Yatra. And 23rd is a soft opening. So the more details will be added on from our senior disciples at the end of the recitation. So please stay tuned. And completely let's engage in our devotional service, engaging our ears and all the senses for the Lord's service. Yes, a quick note to all the reciters. Please rename your Zoom name with your chapter number as well. We request you to add the chapter number to your names and kindly raise your digital hand. Hare Krishna. Let us take the advantage of participating actively and recite Hare Krishna mantra one time after each chapter. Everyone will be allowed, so please take this wonderful opportunity. Yes. Let's start. Hare Krishna Mataji. Hare Krishna Mataji. Om Namo Bhagavate Vasudevaya. Om Sri Krishna Paramatmane Namaha. Srimad Bhagavad Gita Atha Prathamodhyayah Arjuna Vishada Yogaha. Dhritarashtra Uvacha. Dharma Kshetre Kurukshetre Samavedayutsavaha. Mamaka Pandavaschaiva Kima Kurvada Sanjaya. Sanjaya Uvacha. Drishtodu Pandavanikam Vyudham Duryodhanastada. Acharyamupasanghamya Raja Vajanamabravit. Pashyaitam Panduputranam Acharyamahatim Chamum Vyudham Drupadaputrena Tava Shirshena Dhimata Atra Shura Maheshwasaha Bhimarjuna Samayuthi Yuyuthano Viradascha Drupadascha Maharataha Drishtakedushtekitanah Kasiradaschа Vidyavan Purujit Pundipodascha Shaivyascha Narapungavaha Yutha Manishcha Vikrandaha Uttamaudascha Vidyavan Sauhadro Draupadeyascha Sarva eva Maharathaha Asmaham tu visishtaye tanibodhaddijottama Nayaka mama sainyasya samnyartam tan bravimite
भवान् भीष्मश्च कर्णश्च कृपश्च समिरिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तदैव च अन्ये च बहवः शूराः मथर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृत्तः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाह्यहन्यन्ता सशब्दस्तु मुलोऽभवत् तदस्येतैर्हयैर्युक्ते महदिस्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मधुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दत्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुकोशमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराडश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहुः शङ्खाद्दत्तो पृथक् पृथक् सहोषो धार्तराष्ट्राणां हृदयानि व्यधारयते नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता यावदेता निरीक्षेऽहं योद्धुं कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं जयेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुपहृषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान्
कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच दृष्टेमं स्वजनं कृष्णायुयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपधुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् त्वक्चैव परिदश्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुहानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्या पितर पुत्राः तदैव च पितामहः मातुला श्वशुरा पौत्राः श्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानादतायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोकोपहत चेदसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मो विभवत्युत अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते संगरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैर्जेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः संज्ञे रथोपस्थ उपाविशत्
विसृज्य सशरं चापं शोकसंविघ्नमानसः। ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे, कृष्ण हरे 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 राम हरे राम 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 हरे हरे। हरे कृष्ण राम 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 हरे हरे। हरे राम। ओम कृष्ण परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं वीक्षितन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वा कष्मलम् इदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरम् अर्जुन। क्लैप्यम् आस्पकमपात नैतत्त्वयुपपद्यते शूद्रं हृदय दर्बल्यं त्यक्त्वा वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्मम् अहं संख्ये द्रोणं स मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हौ हरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैश्यम् अभिकलोके हत्वा च कामांस्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रदिक्तान् न सैदत्विद्म कदरन्नो करियो यद्वा जयेम यदि वा नो जयेयुः। यान्येव हत्वा न जिजीविषामः देव स्थिता प्रमुखे दातराष्ट्राः। कार्पण्यदोषो भगतः स्वभावः पृच्छामि त्वां धर्मसम्मूढसेदाः यच्छ्रेयशान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां प्रपन्नम्। न हि प्रपश्यामि मम बाणोद्यात् यशोऽहमुच्चोषणं क्रियाणाम् अवाप्य भूमा असपत्नवृद्धं राज्यं सुराणाम् अभिसाधिपत्यम्। संजय उवाच एवं उक्त्वा हृषीकेशं गुडाकेश परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तुष्टिं बभूवः। तम् उवाच हृषीकेशः प्रहसन् इव भारत सेनयोरुभयोर्मध्ये वीक्षितं तम् इदं वसः। श्रीभगवानुवाच अशोष्यान् अन्वशोषस्त्वं प्रज्ञावादांश भाषसे कदा शून् अगदांशुंश नानुशोषन्ति पण्डिताः। न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न विविष्यामः सर्वे वयम् अधः परम्। देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्ध्रप्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शासु कौन्तेय
शीतोष्ण सुख दुःखदाः आहमाबायिनो नित्यास्तां स्थितिशश्व भारत यं हि न व्यदवन्ति ते पुरुषं पुरुषर्षभं समदुःख सुखं धीरं सोमृत्वात् कल्पते नासदो विद्यते भावो नाभावो विद्यते सदः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं तदं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्ते इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्मात् भारत ययेनं वेत्ति हन्तारं यशैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः यजो अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येनम् अजमव्ययं कथं स पुरुषः पार्थ गङ्गादयति हन्तिहम् वासांसि जीर्णानि यथा विहाय नवानि कृह्णादि नरोपराणि तदा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं सिन्तन्ति शस्त्राणि नैनं दहति भावः न सैनं क्लेदयन्त्याभो न शोषयति मारुतः अच्चेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्येव च नित्यः सर्वगतस्थाणो असलेयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मात् एवं विदित्वैनं नानुशोषितुमर्हसि अदसैनं नित्यजातं नित्यं वा मन्यसे मृतं तदा वित्वं महाबाहो नैनं शोषितुमर्हसि जातस्य हि ध्रुवोर्मृत्यो ध्रुवं ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्येते न त्वं शोषितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमत्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चित् येनम् आश्चर्यवत् वदति तथैव सान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न सैव गच्छेत् देहि नित्यम् अवत्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि स्वधर्मम् अभिसावेश्य न विकम्पितुमर्हसि धर्मात्ति युक्ता श्रेयोऽन्यः क्षत्रियस्य न विद्यते यत्रुच्चया सोपपन्नं स्वर्गद्वारम् अभावृतं सुहिनः क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम् अदस्ये त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि तदा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं साभिभूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य सा कीर्ति मरणात्ततिरिच्यते भयात् रणात् भरतं मंस्यान्ते त्वां महारथः येषां सत्त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्य वादांश बहून् वदिष्यन्ति तवाहितः निन्तन्तस्तव सामर्थ्यं ततो दुःखतरं मुहिं हरे कृष्ण।
Is it possible to continue the next verses also, Mataji? Yes, Mataji. Yes, Mataji. Please. तदो वा प्राप्स्यसि स्वर्गं जित्वा वा भोष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युक्ताय हृदनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ तदो युक्ताय युज्यस्व नैवं पापमवाप्स्यसि एषा देवी हिता सांख्ये बुद्धियोगे स्थिवां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पम् अभ्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः ये हे गुरुनन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनम् यामिमा पुष्पितां वासं प्रवदन्त्यविभश्रितः वेदवादरदा पार्थ नान्यत्तस्तीति वादिनः कामात्मानस्वर्गपरा जन्म कर्म बलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां दया भगृदसेदसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन नित्वन्तवो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वदे सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदासन मा कर्मफलहेतुर्भू मा ते सङ्गोऽस्त्वः कर्मणि योगस्थ कुरु कर्माणि संगम त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेणे ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणम् अन्विच्छ कृपणाफलहेतवः बुद्धियुक्तो जहादीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्य अनामयम् श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधाव असला बुद्धिः तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का पाशा समाधिस्तव्यस्तस्य केशव स्थितिः किं प्रभाषेते किम् आसीद व्रजेत किम् श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना दुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमना सुखेषु विगतस्पृहः वीतराग भयक्रोधः स्थितधीर्मुनि उच्यते यस सर्वत्राणाभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते सायं कूर्मोऽङ्गानि व सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्धन्ते निराहारस्य देहिनः
रसवज्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यददो ह्यभिकौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीद मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषु तेषु जायते सङ्गा सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानीन्द्रियैश्चरन् आत्मवष्ट्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नासेदसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धि अयुक्तस्य न सायुक्तस्य भावना न सा भावयदशान्तिर् अशान्तस्य कुतः इन्द्रियाणां हि सरतां यन्मनोनुविधीयते तत्तस्य हरति प्रज्ञां वायुर्नावम् इवाम्पसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि यन्त्रियादेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनः आपूर्यमाणम् असलप्रदिष्टं समुद्रमाप प्रविशन्ति तत्त्वकामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् भुवांश शरदि निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थितिः स्वास्यम् अन्तकाले ब्रह्मनिर्वाणम् उच्यते ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोग नाम दिव्योऽध्यायः। हरे कृष्ण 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 हरे हरे कृष्णा हरे कृष्णा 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 हरे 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 राम राम हरे राम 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 हरे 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 राम हरे राम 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 हरे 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 राम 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 हरे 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 राम हरे राम राम हरे राम। श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्
इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रा च तेन प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तः सङ्गसमाचर सह यज्ञात् प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्वम् एष वोऽस्तिष्ठकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः ते त्वगं भुञ्जते पापा ते ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्माच्चर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ जीवति यस्मात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्त सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्याहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उच्चीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्यम् उपहन्यामि मा प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः एते तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानाविमूढास्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवगं वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मास्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छिन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणं धूमेन व्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा
कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं व्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुधा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे राम कृष्ण हरे हरे कृष्ण राम हरे राम हरे हरे राम राम हरे राम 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 हरे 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 राम राम हरे राम राम हरे राम ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः ज्ञानयोग। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययं विवस्वान् मानवे प्राह मनोर्इक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजस्य विदुः सकलेन महत् योगो नष्टः परान्तप स एव यामायातेद्य योग प्रोक्त पुरान्तनः भक्तोऽसि मे सखा चेति रहस्यम् एतत् उत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद् विजानीयं त्वम् आदौ प्रोक्तवान् इति। श्री भगवान उवाच बाहूनि मे व्यतीतानि जन्मानि तव च अर्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप। आजोऽपि सन् अव्यात्मा भूतानाम् ईश्वरोऽपि सन् प्राक्तिं स्वाम् अधिष्ठाय सम्भवाम्यात्मा मायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो विति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति माम् अतिसो अर्जुन। इतरागा भया क्रोध मनमाया माम् उपाश्रितः बाहवो ज्ञानतपसा पूता मद्भावम् अगातः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजामि अहम्। मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षान्तः कर्माणं सिद्धिं यजन्त इह देवतः। श्रीपरं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मायाश्रितं पुनः कर्म विभागशः तस्य कर्तारम् अपि मां विद्धि अकर्तारम् अव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विचन्ति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वोत्तरं कृतं किं कर्म किम् अकर्मेति कवयोऽप्यत मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वे मोक्षस्यासि शुभात्। कर्माणो यापि बोद्धव्यां च विकर्मणः अकर्मणश्च बोद्धव्यां गहना कर्मो गतिः। कर्माणि अकर्मया पश्चेत् अकर्मजा च कर्मयाः स बुद्धिमान् मनुष्यसेषु स युक्त कृत्स्न कर्मकृत्। यस्य सर्वे समारम्भाः काम संकल्प विवर्जितः ज्ञानी दग्ध कर्माणां तम् आहुः पंडित पादुः। त्याक्त्वा कर्म फलसंगं नित्य तृप्तो निराश्रयः कर्माणि अभिप्रवृत्तोऽपि नैव किंचित् करोति सः। निराशीर्यत चित्तात्मा त्यक्त सर्व परिग्रह
शारीरं केवलं कर्म पूर्वं नाप्नोति किल्बिषं यत्रैच्छा लाभसन्तुष्टो द्वन्द्वितो विमत्सरः समः सिद्ध्वा असिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानान्वशिष्टचेतसः यज्ञाया च तरः कर्म समग्रं प्रविल्यते ब्रह्मार्पणं ब्रह्माहवे ब्रह्मज्ञाओ ब्रह्मणाहुतं ब्रह्मैव तेन गतोऽप्यं ब्रह्म कर्म समाधिना दैवम् एव अपरे यज्ञं योगी न पर्युपश्यते ब्रह्मज्ञाम् अपरे यज्ञं यज्ञैव अपूजुव्यवति श्रोत्रादीन्द्रियाणि अन्ये संयम्नेषु जुह्वति शब्दादीन् विषयान् अन्य इन्द्रियाग्नेषु जुह्वति सर्वाणि इन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मा संयम्य योगन्यो जुह्वति ज्ञानदीपिते द्रव्य यज्ञ तपो यज्ञ योग यज्ञ तथा परे स्वाध्याय ज्ञान यज्ञश्च यथा यः संसिता वृतः अपाने जुह्वति प्राणे पानां तथा परे प्राणापान गतिरुद्ध्वा प्राणायामापरायणेन अपरिण्यतरः प्राणान् प्रणेषु जुह्वति सर्वेऽप्येति यज्ञविदो यज्ञशपिता कल्मषः यज्ञशिष्टामृतमोजो यान्ति ब्रह्मा सनातनम् नायं लोकोऽस्ति याज्ञिष्य कुतो न्यायः कुरु सत्तम एवं बहु विधा यज्ञ विधात ब्राह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञानात्वं विमोक्ष्यसे श्रेयान् द्रैव मया ज्ञानान् यज्ञान् परन्तप सर्वं कर्म किलं पार्थ ज्ञानान् परिश्रमाप्याति तद्विधि प्रणपतेन परिप्रश्नेन सेवय उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तव तत्त्वदर्शिनः यज्ज्ञानात् न पुनर्मोहम् एवं पश्यासि पाण्डव येन भूतानि अशिष्येन द्रारिक्ष्यसि आत्मनि हतो मयि अपि चेत् अशि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानानप्लवनेव वृजिनं सन्तरिष्यसि यथाइदंसि समिदोऽग्नि भस्मासात् कुरुते अर्जुन ज्ञानाग्निना सर्वकर्माणि भस्मासात् कुरुते ततः न हि ज्ञानेन सदृशं पवित्रं हि विद्यते तत्स्वयं योग संसीद कालेनात्मनि विन्दति श्रद्धा लभते ज्ञानं तत्परः संयत सतेन्द्रियः ज्ञानं लब्ध्वा परं सन्तिम् अचेन्द्रियानधिगच्छति अज्ञाश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं न संशयमनः तस्मात् अज्ञानसम्भूतं वित्तं ज्ञानाशिनात्मनः चित्तैवनं संशानं योगम् अतिष्ठोत्तिष्ठ भरत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोग नाम 3-ोऽध्यायः। राम हरे कृष्णा हरे हरे कृष्ण कृष्ण कृष्णा कृष्ण हरे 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 राम राम हरे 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 कृष्ण राम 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 हरे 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 कृष्ण हरे हरे राम कृष्ण हरे हरे राम राम Hare Krishna Prabhu, please unmute.
Yes, Prabhu. Now we can start. కంటిన్యూ చేయమంటారా? Yes, Prabhu. Continue. Chant. ఓం శ్రీ పరమాత్మనే నమః. అథ పంచమోధ్యాయః కర్మ సన్యాస యోగః. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్చేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. శ్రీ భగవానువాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకర ఉభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. జ్ఞేయస్స నిత్య సన్యాసి యో నద్వేష్టి న కాంక్షతి యద్బంధో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సాంఖ్యయోగో పృథక్ బాలా ప్రవదంతి న పండితాః ఏకమప్యాస్థితః సమ్యక్ ఉభయోర్విందతే ఫలం. యత్ సాంఖ్యే ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే. ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయో గతః యోగయుక్తో మునిర్బ్రహ్మ అచిరేణాధిగచ్చతి. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః సర్వభూతాత్మభూతాత్మా కుర్వన్నపి న లిప్యతే. నేవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్. పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్నన్ అశ్చన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రణపన్ విసృజన్ గృహ్ణాన్ గ్రీష్మన్ నిమిషన్నపి ఇంద్రియాణేంద్రియార్థేషు వర్తంత ఇతి ధారయన్. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్యాకరోతి యః లిప్యతే స పాపేన పద్మపత్ర విభాంబస. కాయేన మనసా బుద్ధ్యా కైవలీరేంద్రియైరపి యోగినః కర్మ కుర్వంతి సంగం త్యక్త్యాత్మశుద్ధయే. యుక్తః కర్మఫలం త్యక్త్యా శాంతిమాప్నోతి నైష్టికం. ఆయుక్తః కామకారేణ ఫలే సక్తో నిబధ్యతే. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి. నవద్వారే పురీ దేహి నైవ కుర్వన్న కారయన్. న కర్తుం న కర్మాణి లోకస్య సృజతి ప్రభుః. న కర్మఫల సంయోగం స్వభావస్తు ప్రవర్తతే. నాదంతే కస్యచిత్ పాపం న చైవ సుకృతం విభుః. అజ్ఞేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. జ్ఞానే తు తజ్ఞానం ఏషాం నాసితుమాత్మనః. ఏషామాదిత్యవత్ జ్ఞానం ప్రకాశేత తత్పరం. తద్బుద్ధయస్తదాత్మా తన్నిష్టాస్తత్పరాయణాః. గచ్చంచ పరావృత్తిం జ్ఞాననిర్ధూతకల్మషాః. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని. శునిచైవ స్వపాకే చ పండితాః సమదర్శినః. యః వైతైర్జితః సద్గో येषां साम्ये स्थितं मनः. निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः. न पृच्छेत् प्रियं प्राप्य नोद्विदेत् प्राप्य च प्रियं. स्थिरबुद्धिरसम्मूढो ब्रह्मविद्य ब्रह्मणि स्थितः. बाह्यस्पर्शास्वशक्तात्मा विन्दत्यात्मानि यत्सुखं. स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते. यैः संसृष्टसा भोगा दुःखयोनयः एव ते. आज्यन्तवन्त कौन्तेय न तेषु रमते बुधः. शक्नोति ह्येव यः सोढुं प्राक् शरीरविमोक्षणात्. कामक्रोधोद्भवं वेगं स युक्तः सुखी नरः. योऽन्तसुखोऽन्तान्तराराम तदान्तोर्ज्योतिरेव यः. स योगी ब्रह्मनिर्वाणां ब्रह्मभूतोऽधि निगच्छति. लभन्ते ब्रह्मनिर्वाणां ऋषयः क्षीणकल्मषा. चिन्नद्वैदायुतात्मनः सर्वभूतहिते रतः. कामक्रोधयुक्तानां यतीनां यतयेषाम् अभितो ब्रह्मनिर्वाणां वर्तते वेदात्मनं. स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुषैर्वान्तरे भ्रुवो. प्राणापानसमो कृत्वा नासाभ्यन्तरचारिणौ. यतीन्द्रियमनोबुद्धिः बुद्धिर्मोक्षाः परायणः. जगतेच्छाभयक्रोधः सदा मुक्त एव यः सः. भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं. सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति. ॐ तत्सदिति
श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्ण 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 हरे हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण राम राम हरे कृष्ण कृष्ण हरे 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 राम राम हरे हरे राम। ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षोर्मुने योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्वैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। सुहृन्मित्रार्युदासीना मध्यस्तद्वेषबन्धुषु। साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युत्थ्रितं नातिनीचं चैलाजिनकुशोत्तरं। तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः। उपविश्वासने युञ्जात् योगमात्मविशुद्धये। समं कायशिरो एवं धारयन्नचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं त्वं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः। मनः संयम्य Hare Krishna Chitra Mataji. Hare Krishna. Mataji, maybe we can recite. You can start reciting. Aruna Mataji. I think our network is down. Yes, मनस्संयम्यमच्चित्तः युक्तासीतमत्परः युञ्जन् एवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्था अधिगच्छति नात्यश्नस्तु तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेतस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त्युच्यते तदा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया
यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते संवृद्ध्या दुःख संयोग वियोगं योग संनितं स निश्चलेन योक्तव्य योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामां त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनै शनैरुपरमेद् बुद्ध्या धृतिगृहीत्य आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलम् अस्थिरं ततस्ततो नियम्यैतद् आत्मन्येव वशं नयेत् प्रशान्तं मनसं येनं योगिनं सुखम् उत्तमम् उपैति शान्तं राजसं ब्रह्मभूतम् अकल्मषं युञ्जन् एवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखम् अश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वम् आस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपपं येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थितं स्थिरां चञ्चलं हि मनः कृष्ण परमाति बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन न च गृह्यते असंयथात्मानः योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः अर्जुन उवाच अयति श्रद्धयोपेताः योगाचलति मानसः अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रम् इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपतिः एतन्मे संशयं कृष्ण चेतुम् अर्हस्य शेषतः त्वदन्ये संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगो भ्रष्टो विजायते यथा अथवा योगिनामेव कुले भवति धीमता मे तदि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन
पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्च अधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे राम हरे राम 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 हरे राम हरे हरे राम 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 हरे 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 कृष्ण श्री कृष्ण परब्रह्मणे नमः। श्री भगवानुवाच मय्यासक्तः मनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ज्ञात्वा नेह भूयो यज्ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारा इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयामितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाण्येत्युपधारयाम् अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं ऋषु पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपस्यास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजासास्तामश्चस्ये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिलो मूढाः प्रपद्यन्ते नराधमाः मायया प्रहृतज्ञानाः सुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्तार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानि नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिन्योत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानीत्मात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः तामसैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विददाम्यहं सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः
कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेतसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ब्रह्म त्वद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। Krishna Krishna Hare Krishna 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 Hare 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 Rama Ram Hare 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 Krishna Ram Hare Ram Ram Hare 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 Krishna Krishna Hare Krishna Hare Ram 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 Hare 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 Ram Hare Krishna Ram Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna. ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परब्रह्मणे नमः। अथ श्रीमद्भगवद्गीता अष्टमोऽध्यायः अक्षर परब्रह्म योगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तम् आदिदैवं किमुच्यते आदि यज्ञां कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गा कर्मसन्नितः आदिभूतं क्षरो भावः पुरुषश्चादिदैवतम् आदियज्ञोऽहमेवात्र देहे देहामृतं वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्तत्र संशयः यं यं वापि स्मरन् भावं त्यजन्त्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितः मनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितार अनोरणीयां समानुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसा मनसा चलेन भयेन चैव भ्रुवो सम्यक् सतां परं यदक्षरं वेदविदो वदन्ति विशन्ति अद्यतयो वीतरागः यद्यच्छन्तो ब्रह्मचर्यं चरन्ति
तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरुद्धि विरुध्य च मूर्ध्य आधाय मना प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहारन् मनुस्मरन् यः प्रयाति त्यजन् देहम् स याति परमां गतिम् अनन्या चेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तः पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः ब्रह्मा भुवनालोकः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् आहर्यद्ब्राह्मणो विदुः रात्रिं युगसहस्रान्तं ते होरात्राविधो जनः अव्यक्तव्यक्तया सर्वः प्रभवन्त्याहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्याहरागमे परस्तास्मात्तु भावोऽन्यः अव्यक्तो व्यक्तत्सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परा पार्थ भक्त्या लभ्या स्वनन्यया यास्यान्त्यस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाथा यान्ति तं कालं वक्ष्यामि भरतर्षभा अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयात गच्छन्ति ब्रह्मा ब्रह्मविदो जनः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमः संज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गति हेते जगथा शाश्वते मते एकया यात्यनावृत्तिम् अन्याया वर्तते पुनः नैते स्मृति पार्थ जानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्मयोगो नाम अष्टमोऽध्यायः हरे कृष्णा हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम राम हरे हरे राम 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम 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 हरे राम राम हरे हरे ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते या गुह्यत। श्रीभगवान् उवाच
इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मस्यास्या परन्तपा अप्राप्य मां निवर्तन्ते मृत्यु संसारवत्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभुन्न चा भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अविशं प्रकृतेर्वशात् न च मां तान् कर्माणि निबध्नन्ति धनञ्जय उदासीन नवादासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानान्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसी मासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढाव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं कृतरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार वृक्षामायजुरेव च गतिर्भर्ता प्रभुक् साक्षी निवासः शरणं सुकृत् प्रभवः प्रलयं स्थानं निधानं बीजमव्ययम् तपाम्याहमहं वर्षं निगृह्णामृत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूतपापा यज्ञैर्विष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्या स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्या विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानान्ति तत्त्वेनातश्च्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं प्रकृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जयोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्
शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यास योगयुक्तात्मा विमुक्ते मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदचारो भजते मामनुन्यभाक् साधुरेव सा मन्तव्या सम्यग् व्यावसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्ति निगच्छति कौन्तेय प्रतिजानीति न मे भक्तः प्रणश्यति मां हि पाद्ध व्यपाश्रित्य योऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तदा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयोस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मत्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानां मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्यो योगो नाम नवमोऽध्यायः। सर्वं कृष्णार्पणमस्तु। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। सर्वं कृष्णार्पणम्। हरे कृष्ण। हरे राम राम हरे हरे राम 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 हरे भगवते वासुदेवाय श्रीकृष्ण परमात्मने नमः। अथ दशमोऽध्यायः विभूतिविस्तरयोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामपि अजमा अनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापै प्रमुच्यते बुद्धिज्ञानमसम्मोह क्षमा सत्यं दमः शमा सुखं दुःखं भवाभावो भयं च भयमेव च अहिंसा समता तुष्टिः सबोधानं यशः भवन्ति भावभूतानां मत्त एव पृथग्विधा महर्षय सप्त पूर्वे चत्वारा मानवस्तदा मद्भावा मानसा जाता येषां लोक इमा प्रजाः एतां विभूतियोगं च मम यो वेत्ति तत्त्वतः सोऽविगम्येन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्तमगतप्राणा बोधयन्त परस्परं कथयन्त च मां नित्यं दुष्यन्ते च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तु ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासा स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेत्त त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पदे वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकानिमां स्वं प्राप्य तिष्ठसे कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हे शृण्वतो नास्ति मे मृदम्। श्रीभगवानुवाच
हन्दते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यत कुरु श्रेष्ठा नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादित्य मध्यं च भूतानाम् अन्त एव च आदित्यानामहं विष्णु ज्योतिषां रविरंशुमान् मरीचे मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानां अस्मि वासवः इन्द्रियाणां मनञ्जास्मि भूतानां अस्मि चेतना रुद्राणां शङ्करञ्जास्मि वित्तेशो यक्षरक्षसां वसोना पावगञ्जास्मि मेरो शिखरिणामहं पुरोदसां च मुख्यं मां विद्ये पार्थ बृहस्पते सेनानीनामहं स्कन्दा सरसा अस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेघमक्षरं यज्ञाना जपयज्ञोऽस्मि स्थावराणा हिमालया अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदा गन्धर्वाणां चित्ररथा सिद्धानां कपिलो मुनिः उच्चैश्रवस्तमश्वानां विद्ये माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामद प्रजनञ्जास्मि कन्धर्प सर्पाणाम् अस्मि वासुकी अनन्तञ्जास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमसंयमदामहं प्रह्लादञ्जास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनपवतामस्मि रामशस्त्रभृतामहं यशाणामकरञ्जास्मि स्रोतसा अस्मि जाह्नवी सर्गाणाम् आदिरन्तं च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षय कालो दादाहं विश्वतो मुखा मृत्यो सर्वहरञ्जाः मुद्भवं च मविष्यदा कीर्ति श्रीवाक् च नारीणां स्मृतिर्मेधा धृतिक्षमा बृहस्कामतदास्मानां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरा द्यूतं चलयतामस्मि तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनाम् अप्यहं व्यास कवीनामुशना कवि दण्डोदमयताम् अस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यां मया भूतं चराचरं ज्ञातोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तु देशतः प्रोक्ता विभूते विस्तरयो मया यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथैवा बहुदैत्रेण किं ज्ञातेन तवार्जुन पृष्ठभ्याहमिदं कृष्णम् एकांशेन स्थितो जगत् ओम इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतिविस्तरयोगो नाम दशमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे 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 राम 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 हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे हरे राम हरे राम राम हरे कृष्ण हरे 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 राम हरे राम राम हरे राम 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 हरे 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 कृष्णा जी। Can you please recite chapter 11? Hare Krishna Mataji. Yes, Mataji. Okay. You want me to share screen? Sorry. Mataji, the reciter is not available, so we're just checking with Chapter 11, Mataji. Yes, Mataji.
ओके, हरे कृष्ण। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच मद् अनुग्रहाय परमं गुह्यम् अध्यात्मसंज्ञितं यत् त्वयोक्तं वचस्तेन मोहोऽयं विगतं मम। भवाप्यो हि भूतानां श्रुतविस्तरशो मया तत्त्वकमलपत्राक्ष महात्म्यम् अपि चाव्ययम्। एवम् यथा त्वम् आत्मानं परमेश्वर द्रष्टुम् इच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुम् इति प्रभो। योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽस्तसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून् यदृष्टपूर्वाणि पश्याचार्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्या द्रष्टुम् इच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवं युक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुतम् दिव्यामाल्याम्बरधरम् दिव्यागन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपत्तिट यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तम् अनेकधा अपश्यादेव देवस्य शरीरे पाण्डवस्तथा। ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जय प्रणमम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणं ईशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहुधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिणीं च तेजोराशिं सर्वतो दीप्तमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलाकारद्युतिम् अप्रमेयम्। त्वाम् अक्षरं परमं वेदितव्यं तामस्य विश्वस्य परं निधानम्। त्वाम् अव्ययः शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यन्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताश्च वक्त्रम् स्वतेजसा विश्वम् इदं तपन्तम्। दिव्याय पृथिव्योरिदम् अन्तरं हि व्याप्तं त्वयैक्यने दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्रवर्तितं महात्मम्। अमीहि त्वं सुरासङ्गविशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्ति
इत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्य वसवो ये च साध्या विश्वेश्विनौ मरुतश्चोपमाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्र नेत्रं बहुबाहो बहुबाहुपदं बाहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तताहं नभस्पर्शं दीप्तम् अनेकवर्णं व्यतानानं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु दंष्टाकराळानि च ते मुखानि दृष्ट्वैव कराणालसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनि पलासङ्गैः भीष्मो द्रोणो सुता पुत्रास्तथाशौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वत्परामणा विशन्ति दंष्टाकरालानि भयानकानि केचिद्विलङ्गा दशनान्तरेष्णु सदृश्यन्ते चूर्णिते उत्तमाङ्गैः यथा नदीना बहवोऽम्बुवेगाः समुद्रम् एवाभिमुखद्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राणि अभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीह्यशीघ्रसमानः समन्तात् लोकान् समग्रान् वैदैन् वदनैर्ज्वलन्तिभिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोघ्र प्रतपन्ति विष्णु आख्याहि मे को भवान् उग्ररूपाः नमोऽस्तु ते देववर प्रसीद विज्ञानतुम् इच्छामि भवन्तु माध्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुम् इव प्रवृत्तः रतोऽपि त्वां न भविष्यन्ति सर्वे येव स्थिताः प्रतयन्ति येषु योधाः तस्मात् त्वम् उत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्त्वा राज्यं समृद्धम् मयैव ते निहता पूर्वम् एव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथानि अपि योधवीराः मया हतां त्वं जहिमा व्यवस्थिताः युध्यस्व जेतासि रणे सपत्नं सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान् किरीटिः नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीत प्रणम्य अर्जुन उवाच ताने ऋषिकेश तव प्रकृत्या जगत्प्रहस्यत्सनु अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गैः तस्माच्च ते न नमेरं महात्मन् क्रियसे ब्रह्मणोऽप्य आदिकर्त्रे अनन्तदेवेश जगन्निवास
त्वमक्षरं सत् असत् तत्परं यत् त्वम् आदिदेवः पुरुषः पुराणः तमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वम् अनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वां प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वाः पुनश्च भूयोऽपि नमो नमस्ते नमस्पुरस्तादत प्रतस्तस्ते नमोस्तेस्तु सर्वत्र एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सकेति मत्वा प्रसभं यद्युक्तं हे कृष्ण हे यादव हे सकेति अजानन्त महिमानं तवेदिं मया प्रमादात् प्रणाय नाववापि यच्चावहा सार्थम् असत्कृतोऽसि विहारस सय्यसान भोजनेषु एको तव त्यच्युत तत् समक्षं तक्षामये त्वाम् अहम् अप्रमेयं पितासि लोकस्य चराचरस्य तमस्य पूज्यस्य च गुरुर्गरीयान् न त्वत्समोऽस्य अभ्यधिकः कुतोऽन्यः लोकोत्रयेऽप्य अप्रतिम प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वाम् अहम् ईशमीढ्यं पितेव पुत्रस्य सखेव सख्युः प्रिया रहस्य देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वम् अनन्तमाढ्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञध्यानैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूप शक्य अहं नरलोके द्रष्टुं त्वदन्येन कुरु प्रवीर न मे व्यथामेन च विमूढभावो दृष्ट्वा रूपं घोरम् ईद्रं ममेदम् व्यापेत विप्रीतमना पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य संजय उवाच इति अर्जुनं वासुदेवस्ततोक्त्वा स्वाकं रूपं दर्शयाम आसभूयाः आश्वासया आस च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदर्शनम् इदं रूपं दृष्ट्वानसि यान् मम देव अप्यस्य रूपस्य नित्यदर्शनकाङ्क्षिणः नाहं वेदेर्न तपसा न दानेन न चाजया शक्य एवं विदो द्रष्टुं दृष्टवान् असि मां यथा भक्त्या त्वनन्या शक्या
अहम् एवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः मद्भक्तसङ्गवर्जितः न वैरः सर्वभूतेषु यसमामीति पाण्डव। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण प्रभु जी राम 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 हरे हरे राम कृष्ण राम राम हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे राम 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 कृष्ण हरे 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 राम हरे राम कृष्ण राम राम हरे हरे कृष्ण हरे कृष्ण माता जी। हरे ओम कृष्ण। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। माता जी। Yes, Mataji, please continue. Hare Krishna. यस यस माता जी। अथ द्वादशोऽध्यायः। एवं सततयुक्ता ये अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाते अक्षरम् अव्यक्तम् तेषां के योगवित्तमः। कृष्ण माता जी। Yes, Mataji, you can continue now. Hare Krishna. श्री भगवान उवाच मय्यवेश्य मनो ये मां नित्ययुक्त उपासते श्रद्धया पर्युपेक्षते। Hare Krishna, Mataji. Thank you so much. We'll be having another chance as well. Okay. Now, can we assign this for other devotees, Mataji, with your permission? हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमो मताः। ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः
अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धृता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतत्तप्यशक्तोऽसि कर्तुं मध्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्माद् नो द्विजते लोको लोकान् नो द्विजते च यः हर्षमर्षद्भयोद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षः सुचिर्दक्ष उदासीनो गतव्यदः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समः संग विवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यदोक्तं पर्युपासते श्रद्धदाना मत्परमा भक्तास्तेतीव मे प्रियाः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम 12अध्यायः। हरे कृष्णा कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। हरे कृष्णा माता जी। Shall I start, Mataji? Please, Mataji. I'm audible? Clear, Mataji. Okay. Hare Krishna Mataji. Om Shri Krishna Paramatmane Namaha. Srimad Bhagavad Gita Atha Trayodashodhyayah Kshetra Kshetrakya Vibhaga Yogaha. Arjuna Uvacha Prakrtim Purusham Chaiva Kshetram Kshetrakyam Evata Etat Vedidamicchami Jnanam Niyam Cha Keshava. Shri Bhagavanuvāca idam shariram kaunteya kshetram iti vidiyade edat yo veti tam praguho kshetrajña iti tatvitaha kshetrajñam chabhimam vitti sarva kshetreshu bharata kshetra kshetrajñayo jnanam yadda jnanam madam mama tat kshetram yadchayatruksha yadvigari yadachayat सच यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैः चैव हेतुमद्भिर्विनश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि तसैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं सङ्घातचेतना धृतिः एतच्क्षेत्रं समासेन सविकारं पुरदा कृतम् अमानित्वम् अदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं धैर्यम् आत्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् आसक्तिरनभिष्वङ्गः पुत्रतारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टो भवतिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जन संसदि अध्यात्मज्ञान नित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यथोन्यथा ज्ञेयं यत्तत्र वक्ष्यामि यज्ञात्वात् अमृतमश्नुते अनादिमत्परं ब्रह्म न तत्तत्नासदुच्यते सर्वदा पाणिपादं तत् सर्वतोषि शिरोमुखं सर्वदा स्मृतिपल्लोके सर्वम् आवृत्य तिष्ठति
सर्वेन्द्रियगुणापाशं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभूतैव निर्गुणं गुणभोक्तृ च बहिरन्तः च भूतानाम् अचरं चरम् एव च सूक्ष्मत्वात् तत् अविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् इव संस्थितं बोधपत्तृ च तज्ञेयं रजिष्णुर्प्रभविष्णु च ज्योतिषामभितज्योतिस्तमसः परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितं इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासदः मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारां च गुणां चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषप्रकृतिस्थोगी पुंसे प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य तत् असत्यो निजन्मषु उपद्रष्टानुमन्दा च तथा भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि न च भूयोऽभिजायते ज्ञानेनात्मनि पश्यन्ति केचित् आत्मानम् आत्मनः अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वम् एवमचानन्तः श्रुत्वानेभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् तत्त्वं तावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि परदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्वा विनश्यन्तं यः पश्यति च पश्यति समं पश्यन् हि सर्वत्र समवस्थितम् ईश्वरं न हिनस्तात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं च पश्यति यथा भूतपृथक् भावम् एकस्थम् अनुपश्यति तद एव विस्तारं ब्रह्म सम्पत्तिरे तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वकथं संस्यात् आकाशं लोपलिप्यते सर्वत्रावस्थितो देहे तदात्मा लोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकम् इमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयो एवम् अन्तरं ज्ञानचक्षुषा बोधप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः हरे कृष्ण हरे कृष्ण Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare Ram, Hare, Hare Ram, Hare Hare Rama, Hare, Hare Hare Rama, Ram, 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 Hare Hare, Hare Hare Rama, Rama, Hare Rama Hare, Rama, Hare Hare Hare, Krishna, Hare Hare Krishna, Rama, Krishna Rama Krishna, Rama, Hare Krishna Hare Krishna, Ram, Hare. Hare Krishna Ram, Hare Hare Hare, Hare Ram. Rama. हरे कृष्ण माताजी। Hare Krishna, Mataji. ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानैज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदै ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजः प्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृति संभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानगा रजो रागात्मकौ विद्धि तृष्णसंगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम्
तमस्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तदा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत लोभः प्रकृतिरारम्भः कर्मणामशमस्पृहा रजस्तेषानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यथा सत्त्वे प्रवृद्धे तु प्रलयन् यान्ति देहभृत् तथोत्तमविधान् लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीयस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजस्ततु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वं संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्त मध्ये तिष्ठन्ति राजसाः जघन्यगुणरावृत्तिस्त अधो गच्छन्ति तामसाः नान्यगुणेभ्यः कर्तारै यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतान्तीत्याक्रीन् देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते कैर्लिङ्गैस्त्रीन् गुणानेतान् अतितो भवति प्रभो किमाचार कथै चैन्ता स्त्रीन् गुणान् नतिवर्तते प्रकाशञ्च प्रवृत्ति श्री भगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःख सुख स्वस्थः समालोष्टांश काञ्चनः तुल्या प्रिया प्रियो धीरस्तुल्य निन्दात्म संस्तुतिः मानापमानयोस्तुल्यस्तुल्या मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते माञ्चयो विचारेण भक्ति योगेन सेवते न गुणात् समतीत्वैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखैस्वैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे हरे राम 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 हरे हरे राम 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 राम। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतस्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूल्यान्यनुसन्ततानि कर्मानुबन्धिनी मनुष्यलोके न रूपमस्येह तदोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा
अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यत् गत्वा न निवर्तन्ते तद्धामा परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शारीरं यदवाप्नोति यच्चाप्युत्र कामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानां वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मान्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमपि यच्चाग्नौ तत्तेजो विद्धि मामकं गामविस्या च भूतानि धारायाम्यहमौजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वामिमौ पुरुषौ लोके क्षराक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्याव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमनाम योगो नाम पञ्चदशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे राम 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 हरे हरे। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। षष्ठोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानदमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यम् अक्रोध त्याग शांति अपैथुनम दायभूतेष्वलो लुप्त्वं मार्दवं हरिरचापलं तेजक्षमादिति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत।
दम्भो दर्पोऽभिमानश्च क्रोध दर्पोऽभिमानश्च क्रोध पारुष्यमेव च अज्ञानं चाभिजातश्च पार्थ सम्पदमासुरीं दैवी विमोक्षाय निबन्धायासुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डवौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरत प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदा असत्यम् अप्रतिष्ठं ते जगत् आहुरनीश्वरम् अपरस्पर सम्भूतं किम् अन्यत्कामहैतुकम् एतं दृष्टिम् अवस्तभ्य नस्तात्मानोऽल्पबुद्धयः प्रभावन्त्य उग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्ताम् अपरिमेयां च प्रलयान्तम् उपाश्रिताः कामोपभोगपरमा एतावद् इति निश्चिताः आशापाशसतैर्बद्धाः कामक्रोधपरायणाः इहन्ते कामभोगम् अन्यायेनार्थसञ्चयान् इदम् आद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदम् अस्तिदमपि मे भविष्यति पुनर्धनम् अशौ मया हतशत्रुः हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽभिजनवान् अस्मि पुण्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धान् धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मा परदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानाहं द्विषता क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रम् अशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि मामा प्राप्यैव कौन्तेय ततो यान्ति अधमां गतिं त्रिविधां नरकस्येदं द्वारं नाशनम् आत्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचारत्यात्मनः श्रेयस्ततो याति परां गतिम् यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न स सिद्धिम् अवाप्नोति न सुखं न परां गतिम् तस्माच्चास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहारसि ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा
कृष्ण कृष्ण हरे राम हरे राम हरे राम राम हरे राम हरे राम हरे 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 कृष्ण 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 राम हरे राम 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 हरे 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 कृष्ण। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्यमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्च स्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मयि चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं येषां भेदमिमं शृणु। आयसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा वृद्ध्या आहारा सात्विकप्रियाः। कट्वं ललवणातुष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयाप्रदाः यातायामां गतरसं भूतिपर्युषितां च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विद्धि दृष्टो य इच्यते यष्टव्यमेवेति मनस् समादाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठा तं यज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम् श्रद्धाविहरितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यामहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् साध्यायाभ्यास्तनैं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमनपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिहं प्रोक्तं राजसैञ्चलमध्रुवम्। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः
परस्योऽस्यादनार्थं वा तत्तामसमुदावृतं दातव्यमति यद्धानं दीयते दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतिम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतिम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदावृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्चाविताः पुरा तस्माद्धूमित्युदावृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्तास् सततं ब्रह्मवादिनां तदित्यनपि संदाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतद्युपज्यते प्रशस्ते कर्मणि तदा सच्चत्तः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव यज्ञे तपसि दाने च स्थितस्तदिति चोच्यते कर्म चैव तदीर्तयं सदित्येवाभिधीयते अश्रद्धाहुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ॐ हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे राम राम ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्ष संन्यास योगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुत्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमं। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव त्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्म फलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं
भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पंचैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पंचैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि न इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ञानं नाना भावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु यज्ञानं विद्धि राजसम्। यत्तु कृष्णवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। नियतं संगरहितम् अरागद्वेषतः कृतम् अपलाप्रेप्सुना कर्म यत्तत्सात्वकमुच्यते। यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। मुक्तसंगो नहं वादी धृत्युत्साह समन्वितः सिद्ध सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्म फल प्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्ष शोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्त प्राक्तसः शब्दः शठो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्ये कार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तामसा कृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। धृत्वा यया धारयते मनः प्राणेन्द्रियः क्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मा कामार्थान् धृत्वा धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादां मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तां च निगच्छति। यत्तदग्रे विषमिव परिणामे मृतोपयं पमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम्। विषयेन्द्रिय संयोगात् यद्दग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतं। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभुरैर्गुणैः। ब्रह्मनक्षत्रिय विशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः। शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं। शौर्यं तेजो तुतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजं। कृषि गौरक्ष वाणिज्यं वैश्य कर्म स्वभावजं परिचार्यात्मकं कर्म शूद्रस्यापि स्वभावजं। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु।
यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्क्रम्य सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ उदस्य च विविक्तसेवी लग्वासी यतवाक्काय मानसः ध्यानयोगो परो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मसस्यान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या माम् अभिजानाति यावान्यच्छास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशतो तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो यद्व्यपाश्रियः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत् त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योज्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृदयस्येऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यदेक्षसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैस्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्युज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति यैमं परमं गुह्यं यद्भक्ष्ये स्वभिधास्यति भक्तिमयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च यैमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावान् अनसूयस्य शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतत् श्रुतं पार्थ त्रयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्छ्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात्
कथयतः स्वयं राजन् संसृत्य संवादं यममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजान् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिः ध्रुवा नीतिर्मतिर्मम यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिः ध्रुवा नीतिर्मतिर्मम ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टोदशोऽध्यायः। ओम शांति हरे राम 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 हरे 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 कृष्ण राम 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 हरे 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 राम हरे Hare Krishna. Prabhuji, you're on mute. Hare Krishna. Hare Krishna. So nice to see everybody chant. It's actually not easy. Spend 3 hours chanting like this. Why there is background noise? Okay. So very congratulate all of you to have this capacity, austerity to chant for 3 hours, hear every verse. Arjuna, when he heard Bhagavad Gita, is completely surrendered to Krishna. That is the difference. Arjuna heard in much shorter time. I think there are some in the net fastest chanting of Gita. They have reached below 2 hours. So if Gita, Sanskrit is our natural language, we can understand it was even less than 1 hour at the time of Arjuna and Krishna's discussion. But the impact that the Bhagavad Gita had on Arjuna hearing was the surrender to Krishna. So if the same benefit is achieved, then we know that we have taken full benefit of Bhagavad Gita, but we keep hearing. It's auspicious because it involves the words of Krishna and his dear devotee Arjuna, and also great personality Sanjaya. Dhritarashtra is only 1 shloka, Duryodhana is 7 shlokas. But Allah, because everything in the presence of Krishna, it is all auspicious for us to hear and benefit from the message. So all of you try to, there is no end to how much you can understand Bhagavad Gita. As I always say, in the first level, we appreciate the concepts. We read the Bhagavad Gita, appreciate the concept. Then the more advanced, we start feeling love of Krishna in the Bhagavad Gita, love of the Acharya, explaining the purport, his devotion to Krishna. So try to keep reading. As you keep reading, it's not only the new meaning what people talk about, I read Gita, new concepts, but we develop more ways to look at what is being spoken, and we feel stronger and stronger. Krishna says in Bhagavad Gita, Sarvadharman Parityaja, we actually feel saying, just take my shelter. Now this shloka you can meditate whole life, 1 shloka. So many shlokas in Gita. You can just meditate whole life, and every, as Srila Prabhupada said, each and every word is for good of the humanity. Right? That's a beautiful book. Take full advantage. And as we are here, we wanted to start welcoming you, those who are planning to come. And some people not planning to come, you can still consider. We're really happy if you come here. Just wait it as. I wanted to show you. I thought I got it. Yeah, here it is.